ऐं ह्रीं श्रीं श्रीमात्रे नमः। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपासाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकलसत्कचा कुरुविन्दमणिश्रेणी गणत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता मुखचन्द्रकलङ्काभमृगनाभिविशेषका वदनस्मरमाङ्गल्यगृहतोरणचिल्लिका वक्त्रलक्ष्मी परिवाहचलन्मीनाभलोचना नवचम्पकपुष्पाभनासादण्डविराजिता ताराकान्तितिरस्कारिणासाभरणभासुरा कदम्बमञ्जरी क्लुप्तकर्णपूरमनोहरा ताटङ्कयुगलीभूततपनोडुपमण्डला पद्मरागशिलादर्शपरिभाविकपोलभुः नवविद्रुमबिम्बश्रीनक्कारीरदनश्चदा शुद्धविद्यां कुराकारद्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोदसमाकर्षदिगन्तरा निजसल्लापमाधुर्यविनिर्भर्त्सितकच्छपी मन्दस्मितप्रभापूरमज्झत्कामे समानसा अनाकलितसादृश्यचुबुकस्त्रीविराजिता कामेशबद्धमाङ्गल्यसूत्रशोभितकन्थरा कनकाङ्गदकेयूरकमनीयभुजान्विता रत्नग्रैवेयचिन्ताकलोलमुक्ताफलान्विता कामेश्वरप्रेमरत्नमणिप्रतिपणस्तनी नाप्यालवालरोमाळिलताफलकुचद्वयी लक्ष्यरोमलताधारता समुन्नेय मध्यमा स्तनभारदलन्मध्यपट्टबन्धवलित्रया अरुणारुणकौसुम्भवस्त्रभास्वत्कटीतटी रत्नकिङ्किणिकारम्यरसनादामभूषिता कामेशज्ञातसौभाग्यमार्दवोरुद्वयान्विता माणिक्यमकुटाकारजानुद्वयविराजिता इन्द्रगोपपरिक्षिप्तस्मरतूणाभजङ्गिका गूढगुल्फा कूर्मपृष्ठजयिष्णुप्रपदान्विता नखदीधिति सञ्चन्ननमज्जनतमो गुणा पदद्वयप्रभाजालपराकृतसरोरुहा सिञ्जानमणिमञ्जीरमण्डितश्रीपदाम्बुजा मराळी मन्दगमना महालावण्यसेवदिः सर्वारुणा अनवध्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा सुमेरुशृङ्गमध्यस्था श्रीमन्नगरनायिका चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवीसंसा कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिगणसङ्गातस्तूयमानात्मवैभवा बण्डासुरवधोद्युक्तशक्तिसेना समन्विता सम्पत्करी समारूढसिन्दूरव्रजसेविता अश्वारूढधिष्ठिता स्वकोटिकोटिभिरावृता चक्रराजरथारूढ सर्वायुधपरिष्कृता गेयचक्ररथारूढमन्त्रिणी परिसेविता किरिचक्ररथारूढदण्डनाथ पुरस्कृता ज्वालामालिनिकाक्षिप्तवह्निप्राकारमध्यगा बण्डसैन्यवधोद्युक्तशक्तिविक्रमहर्षिता। नित्या पराक्रमाटोपनिरीक्षण समुत्सुका। बण्डपुत्रवदोद्युक्त बाला विक्रमनन्दिता। मन्त्रिण्यम्बा विरचित विशुक्रवधतोषिता। विषङ्ग प्राणहरण वाराही वीर्यनन्दिता। कामेश्वर मुखालोककल्पित श्रीगणेश्वरा। महागणेश निर्भिन्न विघ्नयन्त्र प्रहर्षिता। बण्डासुरेन्द्र निर्मुक्त शस्त्र प्रत्यस्त्र वर्षिणी। कराङ्गुलिनकोत्पन्न नारायण दशाकृतिः। महापाशुपतास्त्राग्नि निर्दग्धासुर सैनिका। कामेश्वरास्त्र निर्दग्ध सबण्डासुर शून्यका। ब्रह्मोपेन्द्र महेन्द्रादिदेव संस्तुत वैभव। हरनेत्राग्नि सन्धग्ध काम सञ्जीवनौषधिः। श्रीमद्वाग्भवकूटैक स्वरूप मुख पङ्कजा। कण्ठादः कटिपर्यन्तमद्यकूटस्वरूपिणी। शक्तिकूटैकतापन्न कट्यधो वागधारिणी। मूलमन्त्रात्मिका मूलकूटत्रय कलेभरा। कुलामृतैकरसिका कुलसङ्केतपालिनी। कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी। अकुला समयान्तस्था समयाचार तत्परा। मूलाधारैकनिलया ब्रह्मग्रन्थि विभेदिनी। मणिपूरान्तरुदिता विष्णुग्रन्थि विभेदिनी। आज्ञाचक्रान्तराळस्था रुद्रग्रन्थि विभेदिनी। सहस्राराम्बुजारूढा सुधासाराभिवर्षिणी। तटिल्लता समरुचिः षट्चक्रोपरि संस्थिता। महाशक्तिः कुण्डलिनी विसतं तुतनीयसी। भवानी भावना गम्या भवारण्यकुटारिका। भद्रप्रिया भद्रमूर्तिः भक्तसौभाग्यदायिनी। भक्तिप्रिया भक्तिगम्या भक्तिवस्या भयापहा। साम्भवी शारदाराध्या सर्वाणि सर्वदायिनी। साङ्करी श्रीकरी साध्वी शरश्चन्द्रनिभानना। सातोदरी शान्तिमती निराधारा निरञ्जना। निर्लेपा निर्मला नित्या निराकारा निराकुला। निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा। नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया। नित्यशुद्धा नित्यबुद्धा निरवध्या निरन्तरा। निष्कारणा निष्कलङ्का निरुपाधि।